असोमः आहमजानि गर्भतमा त्वमजासि गर्भतम्म अम्बे अम्बिकम्बा निके नमानयति कसना ससतसुखः सुमतिकां कां वीरवासिनीम्बा गणेशाम्बिकाभ्यां नमः तद्वाचामि ब्रह्मणा पन्दमानसता शास्त्र यजमानो हविर् अयजमानो वरुण अभोतिरुसगुं समान आयुः कर्मोभिः करुणाय नमः। अयं गौः प्रसन्नकर्मी दशधन्मातरं पुरः पितरं च पर्यद्वा गौर्यादिमातृका मनस्तदेवेभ्यो नमः। ॐ ग्रह ऊर्जाहुतयोऽभ्यन्तो विप्रायमतिम्ब तेषां विषक्रियाणां भोहैकमूर्जगुं समग्रमुपयामगृहीत सेन्द्राय त्वा दुष्टं प्रणामे गते यो निरिन्द्राय त्वा दुष्टतमं मा गृहेभ्यो नमः। सर्वोपकारार्थे गन्धाकरपुष्पाणि समर्पयामि, धूपदीपं समर्पयामि। नाभ्या आसीदन्तरिक्षगो श्रीर्नाद्यौहौ समवर्तत प्रजां भूमिदिशः त्रोत्रा तथा लोकान् अकल्पयन्ना शर्कराखण्डखाद्यानि दधिक्षीरकृतानि च आहारो भक्ष्यभोज्यं च नैवेद्यं प्रतिगृह्यतां नैवेद्यं निवेदयामि नैवेद्यान्ते आचमनीयम्। ॐ प्राणाय स्वाहा, पानाय स्वाहा, ज्ञानाय स्वाहा, समानाय स्वाहा, उदानाय स्वाहा। मध्ये मध्ये पानीयम् उत्तरापोषाणं हस्तप्रक्षालनं मुखप्रक्षालनं करोत्नाथे चन्दनं समर्पयामि। कपित्थजम्बूफलचारुवत्करम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं देवी प्रपन्नाति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य त्वं वैष्णवी शक्तिरनन्तवीर्य विश्वस्य बीजं परिमासि माया सम्मोहितं देवी समस्तमेतत् त्वमेव प्रसन्ना भूमुक्तेतु मेधासि देवी जिताखिल शास्त्रसारा दुर्गासु दुर्गभवसागर नवरसंगा श्रीकैटवारी कृतादिवास गौरी त्वमेव ससमाज कृतप्रतिष्ठा ब्रह्मा मुरारिस्त्रिपुरान्तकारि भानु शशि भूमिसुतो बुधश्च गुरुः शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं मन्त्रपुष्पाञ्जलिं समर्पयामि। अवहितदेवेभ्यो नमः। अनया पूज्या अवहिता देवासाङ्गा सपरिवारा।